इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् भारतं न केवलं सम्पूर्णदेशे 5G नेटवर्क इति सेवां विस्तारयति, अपि तु 6G इत्येनां प्रौद्योगिक्यामपि अग्रे समेधते। श्रीमोदिना अद्य भारतीय मोबाइल कांग्रेस इत्येतस्य 7मोपवेशनस्य उद्घाटनं कृतम्। प्रधानमन्त्री नरेन्द्रमोदी श्वः वीडियो कॉन्फ्रेंसिंग इति दृश्यांकनमाध्यमेन 51,000 नवचयनितेभ्यः प्राशासनिककर्मिभ्यः नियुक्तिपत्राणि प्रदास्यति। केन्द्रीय गृहमन्त्रिणा अमितशाहेन उक्तं यत् नूतनापराधन्यायप्रणाल्याः क्रियान्वयनं यथाशीघ्रं भविष्यति। प्रवर्तननिदेशालयेन पश्चिमबंगालस्य मन्त्री ज्योतिप्रियमल्लिकः गतरात्रौ खाद्यान्नवितरणसम्बद्धभ्रष्टाचारप्रकरणे निगडितः। अपि च चीनस्य हाङ्गझौ इत्यत्र एशिया पैराक्रीडायां भारतेन सम्प्रति यावत् ऐतिहासिकं 100 पदकानि समर्जितानि। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतीय मोबाइल कांग्रेस इत्येतस्य 7मोपवेशनस्य उद्घाटनं कृतम्। उक्तं च यत् भारतं न केवलं सम्पूर्णदेशे 5G नेटवर्क इति सेवां विस्तारयति, अपि तु 6G इत्येनां प्रौद्योगिक्यामपि अग्रे समेधते। अद्य राजधान्यां नवदिल्ल्यां भारतमण्डपं स्थले प्रधानमन्त्री अवोचत् यत् प्रशासनं प्रत्येकं नागरिकं यावत् 5G कनेक्टिविटी इत्येनां सेवां प्रापयितुं प्रयासं करोति। एतदर्थं 4 लाख 5G केन्द्राणि निर्मितानि वर्तन्ते। एतानि केन्द्राणि प्रतिशतं 97 मितानि नगराणि 80% जनान् च सौविध्यं यच्छन्ति। भारतं च मोबाइल ब्रॉडबैंड स्पीड सेवायां जगति 18% क्रमात् 43 क्रमे सम्प्राप्तम्। प्रधानमन्त्रिणा उक्तं यत् सर्वकारेण सुनिश्चीयते यत् विकासस्य लाभः प्रत्येकं वर्गाय प्रत्येकं क्षेत्राय च नयेत्। अत्रावसरे वैद्युतिक सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः अवोचत् यत् प्रधानमन्त्रिणः मोदिनः प्रयासैः विगतेषु 10 वर्षेषु दूरसञ्चारक्षेत्रे क्रान्तिकरं परिवर्तनम् आगतम्। साम्प्रतिकः परिवेशः भ्रष्टाचाररहितः, विधिकसमस्यामुक्तः च वर्तते। अपि च दूरसञ्चारक्षेत्रं प्रति प्रधानमन्त्रिणः स्पष्टदृष्टिकोणः अस्ति, यतोहि अयं डिजिटल इंडिया इत्येतस्य प्रवेशद्वारं वर्तते। प्रधानमन्त्री नरेन्द्रमोदी श्वः वीडियो कॉन्फ्रेंसिंग इति दृश्यांकनमाध्यमेन 51,000 नवचयनितेभ्यः प्राशासनिककर्मिभ्यः नियुक्तिपत्राणि प्रदास्यति। रोजगारमेला इत्याख्यः कार्यक्रमः देशस्य 37 क्षेत्रेषु भविष्यति। इमे नियुक्ताः कर्मिणः रेलमन्त्रालये, गृहमन्त्रालये, उच्चशिक्षायां, राजस्वविभागे, अन्येषु च विभागेषु कार्यं करिष्यन्ति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी अवोचत् यत् प्रशासनं साधूनां प्रेरणया समाजस्य विशेषतः पश्चवर्ती जनजातीनां कल्याणाय कार्यम् आचरति। अद्य मध्यप्रदेशस्य चित्रकूटे अरविन्द मफतलाल इत्येतस्य जन्मशताब्दी महोत्सवे प्रधानमन्त्री अवदत् यत् वर्तमानशताब्दं जनजातिसम्प्रदायस्य समग्रविकासाय वर्तते। श्रीमोदिना उक्तं यत् जनजातिगौरवदिवसः अथ पेसाविधिः अस्यां दिशि महत्त्वपूर्णप्रयासरूपे वर्तेते। केन्द्रीय गृहमन्त्रिणा अमितशाहेन उक्तं यत् नूतनापराधन्यायप्रणाल्याः क्रियान्वयनं यथाशीघ्रं भविष्यति। तेन ज्ञापितं यत् न्यायप्रणाली सम्प्रति संसदीयसमितेः विचारार्थं वर्तते। आशास्ते यत् शीघ्रमेव प्रणाल्याः न्यायविधित्वेन परिवर्तनं भविष्यति। तेनोक्तं यत् नागरिकाणाम् अधिकाराणां संरक्षणाय भारतीय दण्डसंहिता
आपराधिकप्रक्रियासंहिता अपि च सम्बद्धविधिः एकस्यामेव प्रणाल्यान्तर्गतम् आनेष्यन्ते। हैदराबाद इत्यत्र सरदार वल्लभभाई पटेल राष्ट्रियारक्ष्यकादम्यां पासिंग आउट परेड इति प्रोन्नतपथसञ्चालनस्य निरीक्षणानन्तरं 75तमदलस्य प्रशिक्षून् सम्बोधयता श्री शाहेन उक्तं यत् संविधानस्य भावम् अनुभवन्तु, सामान्यजनानां कृते मानवीयाधारस्यानुरूपं कार्यं कर्तुं सहानुभूतिपूर्वकं दृष्टिकोणम् आत्मसात् कुर्वन्तु इति। गृहमन्त्रिणा अमृतकालदलस्य अधिकारिभ्यः उक्तं यत् ते प्रगतिशील राष्ट्रनिर्माणाय यथासम्भवं प्रयासं कुर्वन्तु इति। प्रवर्तननिदेशालयेन पश्चिमबङ्गालस्य मन्त्री ज्योतिप्रियमल्लिकः गतरात्रौ खाद्यान्नवितरणसम्बद्धभ्रष्टाचारप्रकरणे निगडितः। मल्लिकः सम्प्रति पश्चिमबङ्गालस्य वनराजमन्त्रिपदं सन्धत्ते। इतः प्राक् असौ खाद्यापूर्तिमन्त्री अवर्तत। निगडनात् पूर्वं प्रवर्तननिदेशालयेन ज्योतिप्रियमल्लिकः 20 होरावधिं यावत् परिपृष्टः। अत्रान्तरे प्रवर्तननिदेशालयेन उक्तं यत् स्वास्थ्यपरीक्षणानन्तरं ज्योतिप्रियमल्लिकः न्यायालये नेष्यते। विदेशमन्त्री डॉ एस जयशंकरेण अद्य ओमानदेशस्य विदेशमन्त्री बद्र अल बुसैदी इत्यनेन सह संवादं कृतम्। डॉ जयशंकरेण एकस्मिन् सामाजिकान्तर्जालसन्देशे उक्तं यत् उभाभ्यां द्विपक्षीयसम्बद्धेषु चर्चा विहिता, अपि च पश्चिमेशियायां संकटेषु विचारविमर्शः अपि अभवत्। उपराष्ट्रपतिः जगदीप धनखडः अद्य उत्तराखण्डस्य रुद्रप्रयागजनपदस्य यात्रां विधाय केदारनाथमन्दिरे पूजार्चनम् अकरोत्। उपराष्ट्रपतिः चमोली जनपदे बद्रीनाथमन्दिरे अपि अगच्छत्। तत्र बद्रीविशालभगवतः देशस्य समृद्धये आशीर्वादकामनाम् अकरोत्। उपराष्ट्रपतिः उत्तराखण्डस्य 2 दिवसीययात्रारतो वर्तते। प्रियाः श्रोतारः, संस्कृतजगता सम्बद्धैः क्रियाकलापैः संवलितस्य साप्ताहिकीति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः अथ न्यूज़ ऑन AIR इति यूट्यूब वाहिन्याः च शनिवासरे मध्याह्ने 20 निमेषाधिकैकवादनतः भविष्यति। एषः कार्यक्रमः पुनः रविवासरे अपि तस्मिन्नेव काले श्रोतुं शक्यते। राजधान्यां नवदिल्ल्याम् अद्य 16 चलनागर-भारत-सम्मेलनम् आरब्धम्। अस्मिन् सम्मेलने नगरेषु कुशल उच्चगुणवत्तायुत नागरपरिवहनप्रणालिकानां रेखाङ्कनं, तेषां क्रियान्वयनादिविषयेषु च विचारविमर्शो विधास्यते। दिल्ली मेट्रो रेल कॉर्पोरेशन लिमिटेड अथ नागरविकासमन्त्रालययोः संयुक्ततत्त्वावधाने समायोज्यमानेऽस्मिन् कार्यक्रमे उद्घाटनविधिं केन्द्रीयमन्त्री श्री हरदीपसिंहपुरी निभालयत्। अस्य 3 दिवसीय सम्मेलनस्य प्रमुखः विषयः एकीकृतं सरलञ्च परिवहनम् अस्ति। जम्मूकश्मीरस्य जम्मूजनपदे अन्ताराष्ट्रियसीम्नि अरनिया RS पुरा क्षेत्रयोः भारतीयसीमसुरक्षाबलस्य पाकिस्तानसुरक्षाबलैः सह प्रवर्तितः संघर्षः अद्य स्थगितः। आकाशवाण्याः वार्ताहरेण सूचितं यत् पाकिस्तानस्य अकारणगोलिकाप्रहारस्य अनन्तरं सुरक्षितस्थलेषु विस्थापिताः जनाः निजगृहेषु प्रत्यागच्छन्ति। उभयोः पक्षयोः संघर्षे 2 सैन्यभटौ 1 नागरिकश्च व्रणिताः सन्ति। चीनस्य हाङ्गझौ इत्यत्र एशिया पैरा क्रीडायां भारतेन सम्प्रति यावत् ऐतिहासिकं शतकं यावत् पदकानि समर्जितानि, यस्मिन् 45 कांस्यपदकानि च सम्मिलितानि सन्ति। ऐषमः ICC क्रिकेट विश्वचषक शृङ्खलायाः अन्तर्गतम् अद्य चेन्नईनगरे दक्षिणाफ्रिका पाकिस्तानदलयोः मध्ये क्रीडा प्रचलति। प्रथमं पणकं विजित्य पाकिस्तानदलेन 70-200 धावनाङ्काः निर्मिताः। दक्षिणाफ्रिकादलं च इदानीं क्रीडिष्यति। इति वार्ताः।